श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादम् शंकरं लोकशङ्करं नमस्तस्यै भगवते शङ्कराचार्यरूपिणी येन वेदान्तविद्येयम् उद्धृता वेदसागरात् शिवशक्त्या युक्तो यदि भवति शक्त प्रभवितुम् न चेदेवम् देवो देव। न खलु कुशला स्पन्दितुमपि अतस्त्वामाराध्याम् हरिहर विरिञ्चादिभिरपि प्रणन्तुम् स्तोतुम् वा कथम् कृत पुण्यप्रभवति चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभि शम्भोः नवभिरपि मूल प्रकृतिभिः चतुश्चत्वारिंशत् वसुदल सार्धम् तव शरण परिणताः त्वदीयम् सौन्दर्यम् तुहिन तुलयितुम् कवीन्द्रः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा या लोकौत्सुक्यात् यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरीशसायुज्य पदवी नरम् वर्षेयांसम् नयन विरसम् नर्म सुजडम् तवा पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलश विस्रस्तसिचयाः हठात्कृत्यत् काञ्चो विगलित दु क्षितौ षट् पञ्चाशत् द्विसमधिक पञ्चाशदुदके हुताशे द्वाषष्टिः चतुरधिक पञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयोखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्जोत्स्ना शुद्धाम् शशियुत जटा मकुटाम् वरत्रा सत्राणस्फटिकघटिका पुस्तक करा सकृन्नत्वा नत्वा कथमिव सताम् सन्निदधते मधुक्षी रद्राक्षा मधुरि मधुरिणा फणितयः कवीन्द्राणाम् चेतत् तपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चिप्रेयस्याः तरुणतरशृङ्गारलहरि गभीरा भिर्वाग्भिः विदधति सतां रञ्जन सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वाम् सह जननि सञ्चिन्तयति यः सकर्ता काव्यानाम् भवति महताम् भङ्गिरुचिभिः वचोर्भेर्वाग्देवी वदन कमला मोद मधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवम् सर्वामुर्वीम् अरुणि मणिमग्नाम् स्मरति यः भवन्त्यस्य त्रस्य ध्वन हरिण शालीन नयनाः सहोर्वश्या वश्याः कति कति न गीर्वाणगणिकाः मुखम् बिन्दुम् कृत्वा कुचयुगमधस्तस्य तदधो हरार्धम् ध्यायेद्यो हर महिषिते मन्मथ कलाम् सद्यः सङ्क्षोभम् नयति वनिता इत्यति लघु त्रिलोकीमप्याशु भ्रमयति रवीन्दु स्तनयुगा मङ्गेभ्यः किरणनि कुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकर शिला मूर्तिमिवयः स सर्पाणाम् दर्पम् शमयति शकुन्ताधिप दृष्ट्या सुखयति सुधाधार सिरया